नमो मित्राणि यन्त्रियार्दागस् प्रति स्वागतम्। अद्य वयं भारतदेशस्य 77तमं गणतन्त्रदिवसं महता गौरवेण आचरन्तः स्मः। मित्राणि, गणतन्त्रदिवसः किमर्थं महत्त्वपूर्णः इति प्रश्नः उदेति। तस्य उत्तरं हि अस्माकं भारतदेशस्य स्वातन्त्र्यं 1947तमे प्राप्तं, परन्तु तस्मादनन्तरं वर्षत्रयात् परमेव गणतन्त्रम् अस्माभिः प्राप्तम्। अर्थात् 1950तमे वर्षे 1950 मध्ये अस्माकं गणतन्त्रं प्राप्तम्। एतस्मिन् दिने एव जनवरी मासस्य 26तमे दिनाङ्के एव 77 वर्षपूर्वं गणतन्त्रम् अस्माभिः प्राप्तम्। अतः एव अद्य वयं बहु आदरेण तथा श्रद्धया गौरवेण च एतद्दिनं बहु उत्तमतया आचरामः। गणतन्त्रार्थं महान् प्रयासः कृतः डॉक्टर भीमराव अम्बेडकर वर्यैः। तेषां कारणेन एव भारतदेशे गणतन्त्रं प्राप्तं। स्मरामः 1950तमे वर्षे अस्माकं भारतीयसंविधानं प्रवर्तितं डॉक्टर भीमराव अम्बेडकर वर्यैः। गणतन्त्रदिवसः अस्मान् स्मारयति यत् जनाः एव राष्ट्रस्य मूलम् इति। चाणक्यमहर्षिः स्व अर्थशास्त्रे उक्तवान् अस्ति, प्रजासुखे सुखं राज्ञः, प्रजानां च हिते हितम्, आत्मप्रियं हितं, प्रजानां तु प्रियं हितं। वयं सर्वे कर्तव्यपालनेन एकतया देशसेवया च भारतं महद्राष्ट्रं करिष्यामः। सर्वेभ्यः 77तमगणतन्त्रदिवसस्य शुभकामनाः। जयतु संस्कृतं, जयतु भारतं, वन्दे मातरम्।